హలో హలో మైక్ టెస్టింగ్. రాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోదవిస్య దధాదనం శ్రీ మహాగణాధిపతయే నమో నమః. ప్రణో దేవే సరస్వతి వాజేభిర్వాజనేవతి దీనామ విత్రయవతో శ్రీ మహాసరస్వత్యై నమః. హరి ఓం దీపదేవి మహాదేవి సర్వాభీష్టప్రదాయని యావత్ పూజావసానకం తావత్ ప్రజ్వలస్తిరాధీపదేవ్యై నమః. అగమార్థం తు దేవానాం గమనార్థం చ రక్షసాం కురు ఘంటారావం తత్ర దేవత వానరాంజనం. మహాలక్ష్మీ స్వరూపిణి దేవదేవతాయే నమో నమః. ప్రార్థనపూర్వక నమస్కారం సమర్పయామి. సార్ ఇటువైపు కూడా వెలిగించారా? यस्य वो नामरूपाभ्यां या देवी सर्वमङ्गलात्रयो सुन्दरनाथं सां सर्वतो जयमङ्गलम् आपदामपहत्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी. ओम श्री लक्ष्मी नारायणाभ्यां नमः. श्री उमामहेश्वराभ्यां नमः. वाणी हिरण्यगर्भाभ्यां नमः. वशे पुरंदराभ्यां नमः. देवदष्टाभ्यां नमः. सीतारामाभ्यां नमः. सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमः. अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरुचिः पुण्डरीकाक्षाय नमः. ओम केशवाय स्वाहा. नारायणाय स्वाहा. ओम माधवाय स्वाहा. ओम गोविंदाय नमः. अक्षतलो नमः वामनाय नमः. श्रीधराय नमः. ऋषिकेशाय नमः. पद्मनाभाय नमः. दामोदराय नमः. संकर्षणाय नमः. वासुदेवाय नमः. प्रद्युम्नाय नमः. अदोक्षजाय नमः. नारसिंहाय नमः. धनाय नमः. उपेन्द्राय नमः. श्रीकृष्णाय नमः. श्रीकृष्ण एते भूमिपालकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे अथ प्राणायामे विनियोगः. ओम भूम भवः वोगुं स्वः वों माः वों जनः वों तपः वोगुं नृत्यं वों तस्सवितरवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. मापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो मम यजमानस्य ब्राह्मणाः तृतीयवारार्धरागलभे वै वसुराः मन्मन्त्रेगलिगे प्रथमपादे जम्बोदीपे व्रतवदशेषदक्षिणप्रदेशे कृष्णागोदावृतं च देशेऽस्मिन् वर्तमानजान्द्रमानेनानुभवादिस्मिन्मत्तराणां पराभव नामदम्वत्सरे उत्तरायणस्याः गिरीष्मरुदौ निजज्येष्ठमादेस्याः शुक्लपक्षे चौतीयाः वासराः वासरस्तोस्ताः अस्याः वासरस्तोत्याः लक्ष्मीवादरे उपवादरे विशेषण विशिष्टायां शुभादिदहोः श्रीमान् श्रीमदाः गोत्रोपवत्याः गोत्रोपवत्याः राहुगणापादिनामदेत्याः भवद्मेदत्याः अर्चनाः नाम निन्दः कुटुम्बानां यजमानस्य गोत्रोद्भवस्य भोगरोलगोत्रोद्भवस्य अनिलरावपूर्णामदेस्य सह कुटुम्बानां समस्तभक्तजनानां क्षेमस्थैर्यधैर्यवीर्यविजयाम्यायरारोग्यैश्वर्याष्टकाम्यार्थमनोवाञ्छाफलहित्यर्थं धनकनकवस्तुवाहनचित्यर्थं वृत्तिव्यापारबुद्ध्योगादिदिने दिने अभिवृद्धिः यजमानस्य मनस्सङ्कल्पित सकलकार्यदिग्विजयाफलहित्यर्थं सकलकार्य आटङ्कदोषनिवासित्यर्थं यजमानस्य नूतन चलनचित्र प्रारम्भोत्सवसमये सकलदेवता परिपूर्णमहदनुग्रह प्रसादसित्यर्थं श्री महागणपतिदेवता महालक्ष्मीदेवता सकलदेवतानुग्रह प्रसादत्यर्थं विदाशक्तिः षोडशोपचार पूजाञ्च करिष्ये आदौ निर्विघ्नेन प्रसमाव्याप्त्यर्थं श्री महागणपतिपूजाञ्च करिष्ये.
यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरुचिः पुण्डरीकाक्षाय नमः। ॐ आचम्यास्तं प्रक्षाल्य पवित्रः पवित्रो भाद्रभाद्राक्षरभवाः यस्मरेतु पुण्डरीकाक्षं भवान्तरादुजगे आगम्याः ముందుకు రండి అమ్మ ముందుకు రండి మీరు ముందుకు రండి అక్కడ వదిలేయండి, పక్కన ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः। ओम उत्तिष्ठन्तो भूतपिशाचाः यदे भूम्बानगाः यदेषां विरोधेन ब्रह्मकर्मसमारभत प्राणायामे विनियोगः। नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः। चलनचित्र सकल कार्य दिग्विजया प्रयच्छतं श्री महागणपतिदेवता महालक्ष्मीदेवता आराधनाञ्च करिष्ये। ओम वक्रतुंड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वदा। श्री महागणाधिपतये नमो नमः। प्रार्थना पूर्वक नमस्कारां समर्पयामि तदंगत्वेन कलशाराधनं करिष्ये। ओम कलशवके विष्णुः कंठे रुद्रासमासदाः चौदसागरा सर्वे सप्तद्भेपावसुन्दराः सयदा सर्वे कलशाम्बुसमासदः। ओम मा कलशे सुतापते पवित्रे प्रसिच्यते आपो वायदकं सर्वं विश्वा भूतान्यापः प्राणावापः वसवापो नमापो अमृतवापः सम्राणापो विराडाप स्वराडाप चन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्याप सत्यवाप सर्वा देवता आपो भूर्भुवस्सवापो। ओम गंगे च यमुने चैव कृष्णे गोदावरी सरस्वती नर्मदे आयात्री महागणपतिदेवता महालक्ष्मीदेवता पूजार्थं दुर्दक्षिणकारकाः पूजा द्रव्यान् सम्प्रोक्ष देवात्मानं सम्प्रोक्ष यजमानस्य आत्मानं सम्प्रोक्ष। सर्वावस्थांगतोऽपि वा यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरुचिः पुण्डरीकाक्ष नमः। ओम अशुनेते पुनरस्पादुदक्षः पुनः प्राणमिहनो देहि भोगं जोक्पश्येम सूर्यमच्चरन्तवन्मदे मृयानस्वस्ति अमृतं वै प्राणः अमृतमावः प्राणानेव यदास्तानमुपाम्यते। श्री महागणाधिपतये नमो नमः। स्थिरो भवा व्रतो भवा शुभको भवा सुप्रसन्नो भवा स्थिरासनं कुरु ध्यानं। गणपतिनि मनस्फूर्तिगा प्रार्थిंचंడి। ध्यानम् एकदन्तं चतुर्हस्तं वाशमङ्कुशधारिणं रदञ्जवरनमूषकध्वजं रक्तं लम्बोदरं जोर्पकर्णकं रक्तवाससं रक्तभक्तानुलिप्ताङ्गो रक्तपुष्पे शुभोजितं भक्तानुगम्भीरं देवं जगत्कारणमच्युतो प्रकृतेत् पुरुषात् परम् एवं ध्यायन्ति यो नित्यं सयोगे योगिनां वरः। नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः। महागणाधिपतये नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि महागणाधिपतये नमः। पादयोः पाद्यम् हस्तयोः अर्घ्यं मुखे शुद्ध आचमनीयं समर्प्यमतः औपचारिकस्नानम् आभोष्टामयोपस्थानभोज्य ददातना महेरणाय चक्षुषे सुपदमोरजः तस्य वाजेतेनः उषधीरिपमातरः तस्मारङ्गमामहो यस्य क्षयाय जन्मदापो जनयदाचना। महागणाधिपतये नमो नमः। औपचारिकस्नानं समर्पयामि वस्त्रार्धक्षदान्नवर्पयामि उभयदार्धक्षदान्नवर्पयामि दिव्यश्रीचन्दनानान्दारयामि। वस्त्रम् अभिवस्त्रा शोभसनान्युनिशाभिनुसुदोकः पूयमानः अभिचन्द्रावर्तवेनो हिरण्यभ्यश्वान् हृदिनो देवसो महागणाधिपतये नमो नमः। वस्त्रार्धक्षदां समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेरस्तः महागणाधिपतये नमो नमः। यज्ञोपवीतार्थे सर्वाभरणार्धक्षदां समर्पयामि। गन्धान् धारयामि गन्धद्वारां दरादृशां नित्यपुष्टां करेशने।
गजान् त्वामियोपक्वये श्रियम् यन्दान्दारयामि अधः कुङ्कुमविलेपनम् आयने देवरायने धूर्वारोहन्तु पुष्पिने यदाश्च पुण्डरीकानि समुद्रस्य गृहायुमे यन्दस्वप्राङ्गणार्धमरिद्राजोर्न कुङ्कुमविलेपनं समर्पपदः पुष्पै पूजयामि ओम गम गणपतये नमः ओम शुभकाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकन्यकाय ओम नमः लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणार्दक्षाय नमः ओम बालचन्द्राय नमः ओम वक्रतुण्डाय नमः ओम दूर्पकन्नाय नमः ओम हेरम्बाय नमः ओम कुन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः श्री महागणाधिपतये नमो नमः नानाविध परिबलपत्र पुष्पाक्षतां समर्पयामि दिव्यपरिमलधूपम् ओम गजाननाय नमः विघ्नराजाय नमः विनायकाय नमः दैवादुराय नमः धिमुखाय नमः प्रमुखाय नमः सुप्रदीपाय नमः सुकृतये नमः सुरादक्षाय नमः सुरारिघ्नाय नमः महागणपतये नमः मान्याय नमः महाकालाय नमः महाबलाय नमः हेरम्बाय नमः लंबजटाराय नमः हस्तग्रीवाय नमः महोदराय नमः मुदुर्कराय नमः महावीराय नमः मंगलस्वरूपाय नमः प्रमदाय नमः प्रथमाय नमः प्राज्ञाय नमः विघ्नकर्ते नमः विघ्नहन्त्रे नमः विश्वनेत्रे नमः विराटपते नमः वाक्पते नमः शृंगारणे नमः शितवत्सलाय नमः शिवप्रियाय नमः पार्वती प्रियपुत्राय नमः रुद्रा गणपतये नमो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि वरसुद्रवेदो गण्डाढ्यो गन्धवत्तमः आग्रे सर्वदेवानां धूपोऽयं प्रदर्ह्यता दिव्यपरिमलधूपमाग्रापयामि ओम वनस्पत्योर्भवे दिव्ये नानागन्धे सुतं विदः आग्रे सर्वदेवानां गणपति धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपान् शुद्धाचमनीयं समर्पयामि నమస్కారం చేసుకుని కొబ్బరి కొట్టండి గణపతికి మళ్ళీ బ్లాక్ బాస్టర్ సార్ శంకరవర ప్రసాద్ మళ్ళీ తర్వాత ఇది మనం అది కూడా మీ ఇద్దరే చేసాం మా కథలో या बलने बला पुष्पायाश्च पुष्पिनेः बृहस्पति प्रचोदास्तानामञ्जन्त्वगम्मदः కొద్దిగా నీళ్లు ప్రోక్షణ చేసి నైవేద్యం పెట్టండి ఓం భద్రం కరణే విష్ణుయామ దేవాః भद्रं पश्येमाक्षपरियत्राः तिरैरङ्गे सुष्ठुभागं सस्तनोभिः वसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नश्चार्क्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शान्ति शान्ति शान्तिः महागणाधिपतये नमः यथाशक्तिः नारिकेल अमृतनैवेद्यं समर्पयामि ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानयं समर्पयामि अस्तो प्रक्षालयामि पाद प्रक्षालयामि शुद्ध आचमनीयं समर्पयामः ताम्बूलार्धक्षतां समर्पयामि भोगे परे जगर्पूरे नागमल्ली दलेरुतं मुक्ताचोलसमायुक्तं ताम्बूलं प्रदर्ह्यताम् हिरण्यपात्रं मदापूर्णं ददाति प्रियसानिधि एकदा ब्रह्मणः उपहरति एकदेवैजमानः यस्तेजो ददाति कर्पूरमहामङ्गलनिरान् दर्शयामि नमस्करोमि बोल गजानन भगवान् की जय बोल गजानन भगवान् की जय
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् श्रीमहागणाधिपतये नमः पादारविन्दयोः वेदोक्तदिव्यसुवर्ण मन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणपराधपूर्वक नमस्कारां समर्पयामि यशदमृत्याजनामोक्यतमः क्रियादिशो नो न सम्पूर्णतां यादिशुद्ध्यो वन्दे तमुच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं श्रद्धाहीनं यत्पूजितं मया देव परिपूर्णं तदास्तु ते अनया ध्यान आवाहनादि षोडशोपचारपूजा च भगवान् सर्वात्मकः एवत्फलं श्री महागणपतिदेवतार्पणमस्तु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु समस्तमङ्गलानि भवन्तु ओम शान्ति शान्ति शान्तिः गणपतिगं ब्रह्मणस्पद आनशृण्वन्नोतमिस्यतहादनं श्री महागणाधिपतिं लोकपालकमावाहयामि स्थापयामि पूजयामि महादेव्ये च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् लक्ष्मीमावाहयामि स्थापयामि पूजयामि स्मरामि स्मरामि वेंकटेश प्रयच्छ प्रयच्छ अलवेल मंगा पद्माव समिति वेंकटेश्वर स्वामी देवताये नमो नमः आवाहयामि स्थापयामि पूजयामि प्रणो देवी सरस्वती वाजे विरवाजनेवती सरस्वत्यै नमो नमः महाधरतिमावाहयामि स्थापयामि पूजयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् दक्षिणामूर्तये नमो नमः आवाहयामि स्थापयामि पूजयामि औपचारिक स्नानं समर्पयामि सकलदेवताये नमो नमः औपचारिक स्नानं समर्पयामि कलशेष महाविष्णुमावाहयामि इदं विष्णुचक्रमे धृतादेवतं समोढमस्य भागं सुरे विष्णुमावाहयामि स्थापयामि पूजयामि महादेव्ये च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मीमावाहयामि स्थापयामि पूजयामि अध्येवता प्रत्ययदेवता सहिता सकलदेवतमावाहयामि स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं परिकल्पयामि सुवर्णनवरत्नाकजदिंहासनं समर्पयामि पादयोः पाड्यं हस्तयोर्घ्यं नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीवेङ्कटेशो वासुदेव प्रद्युम्नामितविक्रमः संकर्षणानिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभ कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षो सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्राकार पुरातनः रमानाथो महीभर्ता भूधर पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भोवन्तैकमोजगः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानंद गोविंदो विष्णोर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति रङ्कीर्तितं यस्य विष्णोर्वदितेजुतः त्रिकालेयपटे नित्यं पापं तस्य न विद्यते राजद्वारे पटे अद्घोरे सङ्ग्रामे ऋभुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत् संशयः ऐश्वर्यं राजसनवानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदनॄणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूरो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारसंवादे वेङ्कटगिरिमहात्म्ये श्रीलक्ष्मी वेङ्कटेशाय नमः नानाविधपरिमलपत्रपुष्पाक्षतनामावलिपूजां समर्पयामि हरिणीं सुवर्णरतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदा ममावह जातवेद लक्ष्मीं मनपगामिनीं
यस्यां हिरण्यं विन्देयङ्गामः संवरुजानः अश्वपूर्वामृतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवी वक्वये श्रीर्मा देवी जुजदा तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिह वक्वये श्रियो चन्द्रां प्रभासां यतता ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां ताम्रणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य बलानि तपसानदन्तमायान्तरायाश्च बाह्या अलक्ष्मी उपहितमां देवतगः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि रास्मेऽस्मिन् कीर्त्यमद्दिं ददातु मे क्षिप्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमजमद्दिं च सर्वान्निन्नु न मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणी ईश्वरे गुं सर्वभूतानां त्वामियो वक्वये श्रियो गोदिं वाचः सत्यमशीमहि वशोनागुं रूपमन्यः समयि श्रीशयदां यदः कर्दमेन प्रजाभूतामहि सम्भवकर्दमा प्रियं भाजय मे कुले मातरं पद्ममालिनी आपश्यन्तु सिग्धानि जिक्लेदव समे गृहे देवी मातरं प्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो ममावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो ममावः तां आवह जातवेद लक्ष्मीमनपगामिनीं हिरण्यं यस्यां हिरण्यं प्रभूतं गावोदाश्वानि विन्ध्येयं पुरुषानः यस्य चिप्रगतो भूत्वा जुहुया दाज्यमन्वहं पञ्चदशसञ्जात्रिकामः सततं जपेद अश्वधायी जगोदायि धनधायि महाधने धनं मे जुजदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्तिष्वाधिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मा क्रोधनजमात्सर्यन्नलभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा भावरिदिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजनवब्रह्मदिशो जैः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मधलायताक्षी विष्णुप्रिये विष्णुमनोनुकूले तत्पादपत्वं महिषन्निधस्वा या सा पद्मासनस्था विपुलकटितटी पद्मभद्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिदा शुभ्रभस्तोत्तरीया लक्ष्मीर्वेङ्गजेन्द्रैर्मणगणयुतैः स्नापिता हेमकुम्भैः नित्यं तावत्महस्ता मम सुहे सर्वमाङ्गल्ययुक्ता शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभान्द्रिनेत्रां भजेऽहम्बां जगदीश्वरीन्दा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् भवे भवेनादि भवे भवस्वमान् बहोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु तदा शिवो
वनस्पुरदोपेदो गण्डाढ्यो गन्धवत्तमः अग्रे सर्वदेवानां धूपोऽयं प्रददक्ष्यता धूपमाघ्रापयामि साक्षितभृत्यं दर्शयामि धूपदीपान्तान् दर्पयामि नैवेद्यान् निवेदयामि या फलनीर्या आफला आपुष्पायाश्च पुष्पिणीः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वदा वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष हेवेदकं सर्वं यत्भूतं यच्च भव्यं वृदामृतत्वस्य जानः यजन्मेरातिरोहति एतावानश्च महिमा ततोऽध्यायाञ्च पुरुषः पादश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्तपदै पुरुषः पादस्येह भवात् पुनः ततो विश्वं जक्रामद शासनानशने अभि विराजो अधिपुरुषः पश्चात् भूमिमदो पुरः देवायज्ञमदन्वता ग्रीष्मयुद्मः शरद्दभिः त्रिसप्तसमितकृताः अभवन् पुरुषं वशो पुरुषं जातमग्रतः साध्यारुजयश्च सर्वहुतः अमृतं वृषदाज्यं पशोगस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये संहृतं वृषदाज्यं पशोगस्थागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञ सर्वहुतः उजस्सामानिजग्निरे छन्दागोऽसि जग्निरे तस्मादश्व अजायन्त गावो जग्निरे तस्मात् जाता अजावयः यत्पुरुषं यददुः परिदाव्यकल्पयन् मुखन्यमस्य कौ बाहु बाहोरपादावुश्चैदे ब्राह्मणस्य मुखमासीत् बाहोराजन्यकृतः ऊरो तदस्य यद्वैष्यः पद्भ्यागो शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् भाजुरजायत नाभ्या आसीदन्तरिक्षं कृष्णोऽध्यौ समवर्धत पद्भ्याम्बोमिर्धितिश्रोत्रात् तथा लोकागो अकल्पयन् वेदाहमेदं वरजं महान्तो आदित्यवर्णं तमदस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन यथास्ते दादा पुरस्ताज्यमदा जहारा विद्वान् प्रतिदश्रतस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योन्यो मरीचीनां पदमिच्छन्ति वेदजः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमरुषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् स देवा असन्मदे निश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे भास्वे नक्षत्राणि रूपम् अश्विनो वासो इष्टं मनिषाणाम् अहं मनिषाणा सर्वं मनिषाणाम् ॐ दशय्यारावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजौ शन्नास्तद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ सुन्ध्वासिञ्झमयजुषा हितप्रदाय नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः परमात्मिकायै नमः वाचे नमः पद्मालया नमः पद्मा नमः जय नमः स्वाहा नमः सदा नमः सुधा नमः धन्या नमः हिरण्मया नमः लक्ष्मे नमः नित्यपुष्टा नमः वां विभावर्ते नमः आदित्ये नमः दीप्ते नमः दीप्ता नमः उदा नमः उदारण्ये नमः कमला नमः कान्ता नमः कामाक्षे नमः क्रोधदम्बा नमः अनुग्रहपदा नमः वां
दीप्ताय नमः लोकजोगविनाशिन्ये नमः वर्णाय नमः लोककल्याणनिधये निधयेऽग्निनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणीतटे रमजा रममाणाय वेङ्कटेशाय मङ्गलम् राजनपरे मदाचार्य पुरोगमे राजाये शत्रुधायास्तु मङ्गलम् नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूते जुहायां विश्वमूर्तिज सम्यग्नस्त्वं वषट्कारस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः सन्तदाभोज्योतिरसोमृतं ब्रह्मभूर्भुवस्सु वरम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तानि तानि प्रदर्शन्ते प्रदक्षिणं पदे पदे पावाहं पापकर्माः पापात्मा पापसम्भवः त्वामिहा प्रिया देवाचरणागतवत्सला अन्यदाचरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष नारायण रक्ष रक्ष परमेश्वर आदनमस्कारान् समर्पयामि सर्व अपराध नमस्कारान् समर्पयामि सरासरं श्री महापरमेश्वरी परमेश्वरार्पणमस्तु। పెట్టేస్తారు
ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయదా ధ్రువం ధ్రువము ధ్రువము All the best.